नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः 22तमः श्लोकः अहं पठामि। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि। अथ श्लोकस्य अस्य पदच्छेदः। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरः अपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि। अनन्तरं श्लोकस्य अन्वयः। नरः यथा जीर्णानि वासांसि विहाय नवानि अपराणि गृह्णाति तथा देहि जीर्णानि शरीराणि विहाय नवानि अन्यानि संयाति। अथ श्लोकस्य अस्य सारांशः भवन्तः शृण्वन्तु। यथा नरः जीर्णवस्त्राणि त्यक्त्वा नूतनं वस्त्रं स्वीकरोति तथा जीवात्मा जीर्णानि शरीराणि उपेक्ष्य नवानि शरीराणि स्वीकरोति। यथा नूतनवस्त्राणि धारयित्वा शैथिल्ये प्राप्ते सति तदुपेक्ष्य अन्यवस्त्रधारणं नूतनवस्त्रधारणं करोति तादृशरीत्या एव आत्मापि जीर्णशरीराणि उपेक्ष्य नवं शरीरं प्राप्नोति इत्येव श्लोकस्य अस्य सारः। धन्यवादः।